जी। स्वामीजन। नारायण। यह पुनरेतत्मात्रेण ओंकारेण अविध्यायीत तम परम पुरुषम अक्षरेण परम पुरुषम अविध्यायीत। प्रश्नोपनिषद वाक्य विषय तत्र ध्येय वस्तु हिरण्यगर वाक्य परब्रह्म वा उत परमात्मा वा इति संदेह। स तेजसि सूर्ये संपन्नः स सामभिरुन्नीयते ब्रह्मलोके ब्रह्मलोकम् इति तद्विदोः देशपरिच्छिन्नस्य फलत्वं फलस्य उच्यमानत्वात् पिण्डापेक्षया प्राणस्य परत्वोपत्तेश्च हिरण्यगर्भ इति पूर्वः पक्षः। परत्वं यथा हिरण्यगर्भस्य परत्वं प्राणस्य हिरण्यगर्भात् परत्वं पिण्डात् परत्वं प्राणः भवति। प्राणात् मनसः प्राणस्य मनसः प्राणस्य प्राणात् परत्वं भवति। एवं तारतम्येन हिरण्यगर्भः इति पूर्वपक्षः। स एतस्मिन् जीवघनात् परात् परपुरुषय पुरुषमीक्षत इति ध्यातव्यस्य ईक्षति कर्मत्वेन व्यपदेशात् ध्यानैक ध्यान ईक्षणयोः एक विषयत्व नियमात्। ध्यानमेव ईक्षणं तत्र यद्यपि तत्र ध्यानं भवति प्रत्ययैकतानता। ईक्षणम् ईक्षतीः ईक्षणं प्रायशः तव ईक्षावनौकसाम् इत्यत्र इत्यस्मिन् व्याख्याने ईक्षा भवति न्यायादिभिः शास्त्रतात्पर्यस्य निश्चयः प्रायशः ईक्षा इति शब्देन। तर्हि तु तत्तु ब्रह्मणि न सम्भवति। तो अत्र तव ईक्षा तत्र ईक्षणयोः ध्यान ईक्षणयोर एक विषयत्व नियमात् तत्र ध्यैचिन्तायाम् ईक्षणस्यापि कश्चित् कयाचित् व्युत्पत्त्या एवमेव अर्थः निष्पद्यते। स एतस्मात् जीवघनात् परात् पर पुरुषय पुरुषम् ईक्षत इति ध्यातव्यस्य ईक्षति कर्मणेन एक नियमात् परिच्छिन्नफलस्य क्रममुक्त्यर्थत्वोपपत्तेश्च स ध्यातव्यः परमात्मा एव इति सिद्धान्तः। इहापि प्रणवः हिरण्यगर्भः अत्र तत्र हिरण्यगर्भः परमात्मा वा इति संदेहः वर्तते। श्री भगवत्पाद भाष्ये श्रीकण्ठात्मकं तु अस्माभिः माताभिस्सरेण अधीतम्। इदानीं रामानुजमते विषयवाक्यपूर्ववत् अथ ध्यायतीक्षित कर्मतया व्यपदिश्यः परमपुरुषः हिरण्यगर्भो वा परब्रह्म भूतः पुरुषोत्तमो वा इति संशयः। अत्र संशयविषयः अपि किञ्चित् भिद्यते। अस्माकं संशयः परमात्मा वा परब्रह्म हिरण्यगर्भो वा अत्र एतेषां परमपुरुषः हिरण्यगर्भो वा परब्रह्म भूतः पुरुषोत्तमो वा इति संशयः। एकद्दी मात्र प्रणवोपासकफलभूत मनुष्यादि अंतरिक्षे साहचर्यात् अंतरिक्षे ऐक साहचर्यात् ब्रह्मलोक रूपफलस्यापि चतुर्मुख लोक चतुर्मुख लोकनिश्चयात् तत्र चतुर्मुख लोक मन्ये चतुर्मुख लोकः ब्रह्मलोक एव हिरण्यगर्भ इति पूर्वः पक्षः उत्तरत्र निरुपाधिक शान्तत्वादि धर्मः परमात्मा ध्यायति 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 ईशत्योः एक विषय ईक्षत्योः अत्र कश्चित् ये मुद्रणे त्रुटिः वर्तते। ध्यायति ईक्षत ईक्षितयो ईक्षित ईक्षित्योः एक विषयत्वेन ध्यायति कर्मापि स एव इत्यर्थः। तत्र ईक्षति कर्मः इति उक्ते सति ईक्षति कर्मः तत्र कर्मः ध्यानं ध्यान इति ईक्षति कर्मणः ध्यानात् ऐक्यार्थात् स एव इत्यर्थः। श्रीकण्ठमतवत् इहापि त्रिपदमेव एतत् सूत्रम् इति वेद्यम्। अत्र ईक्षति कर्म व्यपदेशात् सः इति खण्डत्रयम् अस्य वर्तते। ईक्षति कर्म व्यपदेशात् सः ईक्षति कर्म व्यपदेशात् सः एवं त्रिखण्डः। ईक्षति कर्म एकः व्यपदेशात् द्वितीयः सः अर्थात् परमात्मा एव परब्रह्म एव।
आनन्दतीर्थमते ईक्षति कर्मव्यपदेशात् सः सदैव सौम्य इदम् अग्रे आसीत् इत्यादिक दृष्टिप्रतिपादकम् एकप्रकरणात्मकम् एकप्रकरणात्मकम् सत्शब्दघटित वाक्यविषयः। तत्र सत्शब्दवाच्य प्रधानं वा विष्णुर्वा इति संदेहः। तद् ऐक्षत बहुस्यां प्रजायेय इति बहुभाव बहु बहुभाव बहु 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 भाव धारणात् बहुभावधारणात् निर्विकार श्रुत्ये श्रुते श्रुति अनुपादानात् च तस्य यत्तु भासमा अवा यत्तु भावा कार्यान्मुखस्य किञ्चित् पुस्तकात् अवलोक्य सदैव सौम्य इदमाग्रासीत् इत्यादिकं सृष्टिप्रतिपादकम् एकप्रकरणात्मकं सतशब्दघटितं वाक्यं विषयः। तत्र सतशब्दवाच्यं प्रधानं वा विष्णुर्वा इति संदेहः। तत्र सदैव संविदमग्रे आसीत् इत्यस्यैव अत्र ईक्षति कर्माधिकरणे अस्यैव सन्दर्भः वर्तते इति आनन्दतीर्थमतम्। इत्यादिकं सृष्टिप्रतिपादकम् अनेक प्रकरणात्मकं सत्शब्दघटितं वाक्यं विषयः। तत्र सत्शब्दवाच्यं प्रधानं वा विष्णुर्वा इति संदेहः। तदैक्षत बहुस्यां प्रजा येय इति बहुभावश्रवणात् निर्विकार श्रुत्यानुवाद अनुपादानस्य तस्य बहुभावासंभवात् कार्योन्मुख्यस्वरूपस्य गौणैक्षणप्रधाने संभवात् च प्रधानमेव सत्शब्दवाच्यम् इति पूर्वपक्षः। निर्विकार ब्रह्मणः विष्णोः निर्विकारत्वात् बहुभावः न संभवति। कार्योन्मुख्यरूपस्य गौण ईक्षण प्रधाने अत्र ईक्षण इति पदस्य यदि गौणः पक्षः आदीयते तत्र प्रधानमेव सत्शब्दवाच्यं भवति इति पूर्वपक्षः। तत्येय ऐक्षत तदपोसृजत इत्यादि ईक्षितृत्वस्य सृष्टृत्व श्रवणेन तस्य तेजो अवन्नाभिमानी देवतावत् देवतात्वप्रतीत्या देवतात्मना बहुभावस्य प्रधाने संभवात् प्रत्युत विष्णवैव संभवात् च विष्णुः इति सिद्धान्तः। विष्णोः एव अत्र विष्णोरेव अत्र प्रधाने यत्किमपि व्यावर्तितम् ईक्षितृत्वधर्मस्य और तेजो अन्नाभिमानी देवतात्वप्रतीत्या देवतात्मना बहुभावः प्रधाने न संभवति। अतएव विष्णुरेव संभवात् विष्णुरेव ईक्षति कर्म विष्णोरेव ईक्षति कर्म व्यपदेशः तेन सह इति पदेन विष्णुरेव स्वीकार्यः। सूत्रार्थस्तु सदैव इत्यादि प्रकरण स्थित सदादिशब्दवाच्यः सः। तत्र सः ईक्षति कर्म व्यपदेशात् सः अस्मिन् यः सः पदः वर्तते सदैव सौम्य इदमग्र्यास्। अत्र सदैव सौम्य सः इति पदेन यः सदैव सौम्य इदमग्रे आसीत् इति तो ये प्रायशः व्याकरणदृष्ट्या तु सत् इति पदस्य सः सत् इति कदाचित् रूपं भवति न। तत्र तु विसर्गलोपः भविष्यति स एव सौम्य इदमग्रे आसीत्। यदि पाठभेदः एवं ईक्षति कर्म विदेशात् सत् इति स्यात् चेत् तर्हि तु एतेषां मतमपि समीचीनम्।
सः इति सत् इत्यनेन सः इत्यस्य कथञ्चित् भवति किं पर्यायः? स्वामपदा तत् सत् सत् नपुंसके लिंगे स्वामपदा सः पुल्लिंगे। अच्छा। हाँ जी स्वामपदा। न यत्र सत् इति उक्ते सत् इति संस तत्तु असधातोः सत्तात्मकः स्वामपदा सत्तात्मकः। सत्तात्मकः सत्तात्मकः सत् जी स्वामपदा। और सः भवति सा तु सर्वनाम सन्त सर्व सर्वनाम सः सर्वनाम परामर्शतः। सर्वनाम परामर्शः। जी स्वामपदा। तो तदैक्षते चेत् सूत्रार्थ विष्णुरिति स्थान्तः अत्र सः विष्णुरिव। स्वामी च तत् पदम् अव्ययमपि अस्ति, अतः सर्वनाम प्रतीका। ईदृशी व्युत्पत्तिः तत्रापि वर्तते। ये जी कस्मिन् ये पराप्रवेशिकायाः टीकायां वर्तते। जी स्वामपदा। तत्र सकारः तेन सत् इति निष्पादितं सकारमात्रं। तत्र सः इति नास्ति, सकारः सकारः हलन्तसकारेण। जी स्वामपदा। किन्तु अत्र सत् इति पदं सत्तार्थं वर्तते। यद्वत्र तु सत् नाम सदैव सौम्यदमग्रे आसीत् हाँ और सत्तात्मक। सदः सदैव सौम्यदमग्रे आसीत् सतः सत्तु एव सौम्य इदमग्रे आसीत्। तत्र सत एव वर्तते, सः विष्णुरेव। अत्र स एव इति पुल्लिङ्गनिर्देशात् सः विष्णुः और प्रधानं नपुंसकलिङ्गं भवति। प्रधानं जी स्वामपदा। प्रधानविपेक्षया यदि प्रधानं तर्हि सूत्रार्थः ईक्षति कर्मविदेशात् सत् इति इति स्यात्। यतो हि सः पुल्लिङ्गनिर्देशः अपि वर्तते, अत एव विष्णुरेव न प्रधानम् इति आनन्दतीर्थमत। जी स्वामपदा। इदानीं दहराधिकरणम्। दहराधिकरणे अस्य उदरमुपासते यऋषिवर्तमसु कूर्मदृशः परिसरपद्धतिं हृदयमारुणयो दहरम्। अस्मिन् वेदस्तुत्यां सम्पूर्णं स दहरविद्यायाः सङ्केतः वर्तते। अत उदगानन्द तव धाम शिरः परमं पुनरिह यत् समेद्य न पतन्ति कृतान्तमुखे। तो तदिह हरिविरिञ्चि प्रपञ्चोत्तीर्णस्यापि साधकानुग्रहाय पुरुषयानतया पुरुषस्य परमशक्तिरूप उमाशबलितस्य विरूपाक्षस्य विरूपाक्षः तत्र प्रमात्रप्रमाणप्रमेय इति नेत्रत्रयवतः परब्रह्मणः साक्षात्कारः। सकल संसार निवृत्तिपूर्वकं तत्प्राप्तये तदुपासकानां तद्वाचकप्रणवपराणां भवति इति निरूपितं। तत्र पुरुषयनम् उपासनं च प्रकटयितुं विदम् अधिकरणं प्रस्तूयते दहर उत्तरेभ्यः। दहराधिकरणे ये यः साधकः हरिविरिञ्चि प्रपञ्चोत्तीर्णस्यापि अनुग्रहाय अर्थात हरिविरिञ्चादि प्रपञ्चावच्छिन्नं अधिगम्य अपि साधकः कृतकृत्यतां न प्राप्नोति। पुरुषयानता पुरुषः पुरुषस्य परमशक्तिरूप पुरुषः तत्र पुरुषः हृदये शयानः हृदये स्थितः परमपुरुषः उमाशवलितस्य उमाशक्ति तत्र उमा इति देवी प्रणवस्य उकार मकार अकार इति क्रमेण उमाशबलिकस्य विरूपाक्ष परब्रह्मणः विरूपाक्षः भवति। अत्र अकारः अकारमात्रम् अकारस्य शिवत्वे यदवरदमात्रायाः शिवत्वं तत्र अकार उकार मकार इति क्रमम् आसाद्य तु भवति पुरुषः। उकार मकार अकार इति क्रमम् आसाद्य भवति उमा। तो एवं उभयोः शिवयोः एव अत्र उमाशविलितस्य विरूपाक्षस्य परब्रह्मणः साक्षात्कारः सकलसंसारनिवृत्तिपूर्वकं तत्प्राप्तये तदुपासकानां तदुवाचकप्रणवपराणां भवति। तदुपासकानां प्रणवपराणां तद्भवति ये प्रवर्तते इति निरूपितम्। तस्य पुरुषयानं
पुरुषयनम् उपासनं च प्रकटयितुम् इदमधिकरणं प्रस्तूयते। पुरुषयनं दहरं पुण्डरीकं भीष्मदहरोऽस्मिन्नन्तरः आकाशः तस्मिन्नदन्तस्तन् तदन्वेष्टव्यं तद्वाव जिज्ञासितव्यम्। एवं छान्दोग्ये यदिदमस्मिन् दहर ब्रह्मपुरे दहरं पुण्डरीकम्। ये ब्रह्मपुरम नाम हृदय कमले और पुंडरीकम दहरम पुंडरीकम सर्वेषां मुष्टिपरिमितम ये भवत्येव वामभागे तत्र दहर कमलस्य तत्र लंबत्या कोशसन्निवम वितस्क्यांते नाभिदः एक वितस्ति उपरि आको कोशसन्निवम यह कमलवत् यत् भवति तस्य नाम दहरम्। तो अस्य तस्याभ्यन्तरे पुरुषयनं पुरुषस्य उपासनं प्रकटयितुम् इदम् अधिकरणं स्तूयते। अथ यद् इदमस्मिन् ब्रह्मपुरे दहरं पुण्डरीकं भीष्म दहरो यस्मिन्नन्तरम् आकाशः तस्मिन् यदन्तः। अत्र ब्रह्मपुरे दहरं तस्याभ्यन्तरे भीष्म अर्थात् गृहं तस्य गृहस्य अभ्यन्तरे दहरः तस्य दहरस्य अभ्यन्तरे आकाशः अर्थात् हृदयाकाशे तस्मिन् यदन्तः तस्य हृदयाकाशस्यापि अभ्यन्तरे यः वर्तते स अन्वेष्टव्यम् तदन्वेष्टव्यम् तद्वाव विजिज्ञासितव्यम्। तस्य अभ्यन्तरे यः वर्तते तस्य अन्वेषणं ध्यानादिभिः और हृदयकमलं तत्र किं भवति उत्फुल्लायते। अजपा जपः सपाद कोटि सोहम हंसः इति मंत्रस्य आम्रेडनेन सपाद सप्तकोटि हंस मंत्रस्य उच्चारणेन हृदयकमलम् उत्फुल्लायते। तस्याभ्यन्तरे आकाशः प्रतीयते तस्याभ्यन्तरे भवति तस्याभ्यन्तरे यद् वर्तते आकाशस्य अपि अभ्यन्तरे यद् वर्तते स एव तद्वाव विजिज्ञासितव्यम्। अतएव दहर उत्तरेभ्यः इति सूत्रार्थः दहरादपि उत्तरम् उत जीवः तस्मिन् उत्तरः तरप्तमपः उत्तरेभ्यः उत जीवः न दहराकाशः इह किं भूताकाश उच्यते उत जीवः परमेश्वरो वा इति संदेहः। तत्र आकाशस्य अभ्यन्तरे यः वर्तते यस्य अन्वेष्टव्यः यदन्वेष्टव्यं यद्विजिज्ञासितव्यं तत् यस्मिन् तत् वर्तमानं यद्वर्तते तद् भूताकाश पंचमः आकाशः यद्वा जीवः यद्वा परमेश्वरः। तत्र आकाशशब्दः बहुधा नानार्थेषु प्रयुज्यते। आकाशशब्दस्य व्यतिरूढतया भूताकाशो दहराकाशः। तो अस्य रूढ्या तु आकाशः आकाशो अवकाशः इति उक्त्या आकाशः भवति पंचमः महाभूतः अथवा जीवो दहराकाशः इति अल्पपरिमाणत्वात् तत्र अल्पपरिमाणः अस्यानुभूते अस्य कृते पुनः नारायणीयम् अनुसन्धेयम्। संतापयति संदेहं मापादतरमस्तक तस्य मध्ये वह्निशिखा अणियूर्धा व्यवस्थिता नीलतो यदमध्यस्तात् विद्युल्लेख इव भास्वता। नीवारशूकवत्तन्वी पीता भास्वत्यणुपमा और नीवारशूकवत्तन्वी पीता भास्वत्यणुपमा तस्याः शिखायाः मध्ये परमात्मा व्यवस्थिता। तो अणुपमा इत्यनेन अणोरणीयान् महतो महीयान् इत्यत्र ईयसुन् इत्यनेन अस्थूलम अनन्वम अर्हस्वम इत्यादि एव अत्र सूच्यते। तो व्यापकत्वम् अल्पपरिमाणत्वात् अनुभूते यस्मिन् संभवात् ये जीवपक्षः दहराकाश भूताकाश एव यतो हि दहर आकाश इति पदस्य पंचमे महाभूते आकाशे रूढि वर्तते। तो जीवः इति अनुभूते यस्मिन् संभवात् जीवः भवति अतीव जीवा भवति नीवारशूकवत्तन्वी पीता भास्वत्यणुपमा। ये अणुपमा या पीता भास्वती सा भवति जीवज्योति। ईश्वरः जीवकलया प्रविष्टो भगवान् इति श्रीमद्भागवतवचनात् जीवकलया प्रविष्टः ईश्वरः एव तत्र शिखायाः उपरि
अणोरणीयान् महतो महीयान् इत्यादि रूपेण तत्र तस्याः शिखायाः उपरि वर्तमानः। तो अणुभूते अस्मिन् अल्पपरिमाणत्वात् जीवः अपि सम्भवति। न व्यापी परमेश्वरो दहरः। ये अल्पपरिमाणम् इत्यस्य दहरस्य अल्पपरिमाणम् अस्माभिः अधीतम् अर्भकौकत्वात् इत्यस्य व्याख्यानावसरे, किन्तु अन्य अथवा जीवो दहर, आकाशः जीवः और न व्यापी परमेश्वरो दहरः। तो ये दहर इति पदेन श्रीकण्ठाचार्य मते श्रीकण्ठाचार्य मतं भवति पाशुपतमतं। तत्र दहर आकाशः, तत्र दहरं परमेश्वरस्य दहरम् अत्र अभिप्रेतं, न तु प्रतिजीवावच्छिन्नं हृदयाकाशम् इति वाक्यं समञ्जसं भवति। न च वाच्यं यथाग्नेयादीनां षण्णां यागादीनां अमावास्या पौर्णमास्या कालयोः तदुत्पत्तिवाक्यविहितयोः अपि अमावास्यायाम् अमावास्यया यजेत, पौर्णमास्यां पौर्णमास्यया यजेत, पौर्णमास्या यजेत इति वाक्ययोः कोणाभ्यां तृतीयान्ताभ्याम् अमावास्या पौर्णमासी पदाभ्याम् अनुद्यमानो मानयोः अपि सप्तम्यन्ताम् अमावास्या पौर्णमासी पदो पात्तयोः पुनर्विधानं तद्वद् इहापि स्यात्। अस्य न परमेश्वर हृदयं न दहराकाशः परमेश्वर दहराकाशः व्यापक इति वाक्यं समञ्जसं भवति। कथं न भवति? तत्र उदाहरणं मीमांसाया उदाहरणं दीयते। ये अमावास्या पौर्णमास्या कालयोः तदुत्पत्तिवाक्यवत्। अमावास्यायाम् अमावास्यया यजेत अस्मिन् तृतीया, अमावास्यायां सप्तमी वर्तते द्विवेदी। अमावास्यायाम् अत्र सप्तमी विभक्ति भविष्यति। अमावास्यया अत्र तृतीया, अमावास्यायां यजेत, पौर्णमास्यां सप्तम्यां पौर्णमास्या यजेत। तत्र वाक्ययोः गौणाभ्याम् अत्र तृतीयान्ताभ्याम् अमावास्या पौर्णमासी पदाभ्याम् अनुद्यमानयोरपि सप्तम्यन्तां सप्तमयन्ताम् अमावास्या पौर्णमासी पद उपात्तयोः पुनर्विधानं तद्वत् इहापि स्यात्। इहापि नाम तत्र परमेश्वरस्य दहराकाशस्य व्यापकत्व प्रसंगे तयोर्वाक्ययोः वाक्ययोः षण्णां यागानां प्रयोगैक्यस्य औत्सर्गिकतया पौर्णमास्यां प्राच्याङ्गानुष्ठानपूर्वकं पौर्णमासी त्रिकम् अनुष्ठाय अमावास्यायां प्राप्तायाम् अमावास्या त्रिकम् अनुष्ठाय। ये अमावास्यायां कश्चित् त्रिविधम् औत्सर्गिक तत्र षड्विधं यागं भवति। पौर्णमास्यायाः अनन्तरं त्रिकम् और अमावास्यायाः अनन्तरं त्रिकम्, एवम् आहत्य षण्णां यागानां प्रयोगैक्यम् उभयो एकस्मिन्नेव वाक्ये अमावास्यायाम् अमावास्यया और पौर्णमास्यया इति तृतीयान्तेन षण्णां प्रयोगे ऐक्यम् एव तावत् अभिप्रेतं। पौर्णमास्यां प्राच्याङ्गानुष्ठानपूर्वकं पौर्णमासी त्रिकम् अनुष्ठाय तदनन्तरम् आदौ पौर्णमासी पदं पश्चात् आगच्छति। नहीं, अमावास्यायाम् अमावास्यया यजेत, पौर्णमास्या यजेत। अत्र ये तत्र अर्थक्रमे सर्वादौ भवति पौर्णमास्याम् अनुष्ठेयत्रिकम्, अमावास्यायाम् अमावास्यया अनुष्ठेयत्रिकम्। एवं उदीच्याङ्ग समापन प्रसंगात् किं भवति? अमावास्यायां प्राप्तायाम् अमावास्यायाम् आदौ पौर्णमासी, यद्यपि वाक्ये पौर्णमासी पश्चात् वर्तते, तथापि अनुष्ठाय अमावास्यायां प्राप्तायाम् अमावास्या त्रिकम् अनुष्ठाय उदीच्याङ्ग समापन प्रसंगात् ननु यदि
यवान् वा इत्यादिकं दहराकाशस्य स्वरूपतो व्यापकत्व परम न भवेत्। यावान् वा अर्थात यावात् तत्र आकाशस्य यत् यावान् वा बहिरे स्थूलाकाशे भूताकाशे यत् किमपि विद्यते तत्सर्वं दहराकाशे अभिविद्यते इति श्रुत्या दहराकाशस्य स्वरूपतो व्यापकत्वपरं न भवेत्, किन्तु अतिसूक्ष्मत्वपरम् एव भवेत् तदाग्रे वर्ण्यमानम्। अत्र सूक्ष्मत्व व्यापकत्वयोः तारतम्यं वर्तते। यत् सूक्ष्मं तत्तत् व्यापकं, यत् स्थूलं तत्तत् तत्तत् न व्यापकम् इत्यादिकं दहराकाशस्य स्वरूपतो व्यापकत्वपरं न भवेत्, किन्तु अतिसूक्ष्मत्वपरम् एव भवेत् तदाग्रे वर्ण्यमानं द्यावा पृथिव्यादि समाधानाधारत्वं कथमुपपद्यत इति चेत् वचनबलात् इति ब्रूमः। द्यावा पृथिव्यादि समाधानं यत्किमपि यावान् वा बहिराकाशे वर्तते स्थूल आकाशे तावत् हृदयाकाशे भी वर्तते, तो तत्र यावा पृथिव्यादीनां समाधान आधारत्वम् येषामपि हृदयकमले हृदयान्तर्दहराकाशे अस्य आधारत्वं कथम् उपपद्यत इति चेत् वचनबलात् इति ब्रूमः। श्रूयते हि तैत्तिरीयेऽपि समानप्रकरणे हृदयं प्रक्रम्य तस्यान्ते सुशिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम्। तस्यान्ते सुशिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं। ननु उच्यमानम् अपि संभावितं कथं श्रद्धेयम् इति चेत् उच्यते सूक्ष्मत्वं वा व्यापकत्वं वा इति यत्र मीमांसते। उच्यमानम् अपि असंभावितं कथं श्रद्धेयं यत् ननु उच्यमानं तत्र तैत्तिरीये समान यदि वचनबलादिति ब्रूमः, वचनबलात् तत्र वचनं क्व प्राप्यते क्व वर्तते इति वीप्सायां तैत्तिरीये समानप्रकरणे तत्र प्रोक्तं हृदयं प्रक्रम्य तस्यान्ते किं वर्तते तैत्तिरीये उपनिषदि अपि तैत्तिरीये अपि वर्तते और परिशिष्टे अपि वर्तते। तत्र हृदयं चाप्यधोमुखम् ऊर्ध्वम् अधोमुखम् हृदयं चाप्यधोमुखम् नाभ्याम् उपरि तिष्ठति तस्य मध्ये वह्निशिखा अणिर्यूर्ध्वा तस्य मध्ये महानग्निर् विश्वार्चिर विश्वतोमुख सोग्रभुग्विभजन् तिष्ठन् आहारमजरक्तवीपि तिर्यगो ऊर्ध्वमदश्रायी रश्मयस्तस्य सन्तताः सन्धापयति स्वं देहम् आपादतलमस्तगः। तस्य मध्ये वह्निशिखा हृदयकमलं तस्य मध्ये महानग्निर्हि महानग्नेः अभ्यन्तरे वह्निशिखा वह्निशिखायाः अग्रभागे तस्य मध्ये वह्निशिखा अणिर्यूर्ध्वा व्यवस्थिता नीलतो इदमध्यस्तात् विद्युल्लेखैव भास्वरा इत्यादिभिः तत्र वचनबलात् सूक्ष्मत्वमपि वर्ण्यते और व्यापकत्वपरं तन्न भवति इति पूर्वपक्षः अस्ति। दहरविद्योपासकस्य ब्रह्मलोक प्राप्त्यनन्तरम् उपयोगी भोगस्थानोपभोगकरण भोग्यजातम् उच्यते। अस्य दहरविद्योपासकस्य ब्रह्मलोक प्राप्त्यनन्तरम् उपयोगी भोगस्थान भोगोपकरण भोग्यजातम् उच्यते। तत्र ध्यावा पृथिवीग्रहणं सकल भोगस्थानोपलक्षणम् अग्निवायु चन्द्रसूर्यग्रहणं सकल भोग उपकरणोपलक्षणम् यच्च इहास्ति यच्च नास्ति सर्वं तदस्मिन् समाहितम् इति भोग्यजातम् उच्यते। क्वचित् वर्तते स्वर्ग विषये भोग्यं भोजनशक्तिश्च अस्य उत्तरार्धः न स्फुरति। भवता रामचन्द्र महाभागा भोग्यं भोजनशक्तिश्च भोज्यं भोगं भोगः भोग्यशक्तिश्च भोगशक्तिश्च स्वर्गे भवति। भोग्यजातम् उच्यते यत् अस्योपासकस्य इहलोके विद्यते यच्च इहलोके तदानीं न विद्यते नष्टं भविष्यत् चेतनात्मकं भोग्यं तत्सर्वम् अस्मिन् दहराकाशे समाहितम् इति तस्य अर्थः। अग्ने यो हि अस्य इतः प्रेतेन तमिह तद्दर्शनाय लभते अथ ये चास्या जीव ये च प्रेताः यच्चान्यदिच्छन्न लभते सर्वं यदत्र गत्वा विन्दत इति श्रुत्वा इति श्रुत्या एव अग्रे तथा विवृतत्वात्।
तच्च ब्राह्मलौकिकं भोगस्थानोपभोगकरणजातं द्विविधम्। अस्माभिः टीका पठ्यते यद्वा शिवार्गमणिटीका इति प्राप्ते ब्रूमः परमेश्वर एव दहराकाशः। अच्छा, ये अस्माभिः शिवार्गमणिटीका गीता एतावता इति अल्पपरिमाणत्वात् तस्यानुभूते अस्मिन् सम्भवात् न व्यापी परमेश्वरो दहरः इति पूर्वपक्ष इति शंका इति संदेहः तन्निराक्रियते न परमेश्वर दहरः इति प्राप्ते ब्रूमः परमेश्वर एव दहराकाशः। कुतः उत्तरेभ्यो अपहत पाप्मत्वादिभ्यो धर्मेभ्यः येष अपहत पाप्मा विजरो मृत्युर्विशोको विजिगित्सा विजिगित्सति विजिगित्स विजिगित्सो पिपासः सत्यकाम सत्यसंकल्पः इति वाक्यशेष सिद्धेभ्यः त एते कथं संसारिणी जीवे संभवन्ति तस्माद् ईश्वर एव दहराकाशो अपहत पाप्मत्वादिषु अपहत पाप्मत्वादि गुणक ईश्वर एव दहराकाशः। इदानीम् अस्य शिवार्गमणिदीपिका अधीयते। परमेश्वर एव दहराकाशः। तो यावान् वा अयमाकाश इति बाह्याकाशस्य साम्या उक्ति अनन्तरम् उभे अस्मिन् द्यावा पृथिवी अन्तरेव समाहिते उभौ अग्निश्च वायुश्च सूर्या चन्द्रमसा उभौ विद्युन्नक्षत्राणि यच्चास्येहास्ति तत् यच्च नास्ति सर्वं तदस्मिन् समाहितम्। तो तत् भूताकाशेन वेद भूताकाशे यद् भवति तद् सर्वं हृदयाकाशेऽपि समाहितम्। यद् भूताकाशे नास्ति तच्च वर्तते। तो एवं भूताकाशे तत्सर्वं यच्च नास्ति सर्वं तदस्मिन् समाहितम् इति द्यावा पृथिव्यादि समाधानाधारत्ववर्णनम् इति संगच्छति। हृदयाकाशे द्यावा पृथिवी सर्वम् अस्मिन् समाहितम् इति वर्णनम् अपि वर्त्यते। कथं प्राप्तम् एवं तत् वचनात् तस्मात् स्वरूपेण व्यापकः परमेश्वर एव दहराकाश इत्याशङ्क्याः न व्यापी परमेश्वर। पूर्वपक्ष अयमाशयः यावन् वा इत्यादि वाक्यं भूताकाश साम्य प्रतिपादनेन दहराकाशस्य व्यापकत्वपरं न भवति किन्तु दहराकाशे नैव दहराकाशस्य साम्य प्रतिपादनेन अति सौक्ष्म्यपरत्वम्। अत्र व्यापकत्व सौक्ष्म्य इति शब्दयोः अत्र विभ्रमः वर्तते। वादिना आशङ्क्यते तत्र यावान् वा इत्यादि वाक्यं भूताकाश साम्य प्रतिपादने तत्र यावान् वा इत्यनेन तत्र मृत्तिका गोभू हिरण्य यत्किमपि गुञ्जा पुञ्जादिकं बाह्ये अस्माभिः अवलोक्यते तत्सर्वं हृदयाकाशे भवति इत्यस्य अभिप्रायः नास्ति। यथा बाह्याकाशे भौताकाशे सर्वं विश्ववैचित्र्यं वर्तते तथैव हृदयाकाशेऽपि वर्तते इति केवलम् अत्र साम्यता मात्रं श्रुतेः तेनैव तस्य उपमानोपमेय भावो नान्वेति दहराकाशेन अयम् इत्यस्य दहराकाश न भवति व्यापक किन्तु दहराकाश यावान् वा इत्यादि वाक्यं भूताकाश साम्य प्रतिपादनेन दहराकाशस्य व्यापकत्वपरं न भवति किन्तु दहराकाशे नैव दहराकाशस्य साम्य प्रतिपादनेन अतिसौक्ष्म्यपरम्। तत् दहराकाशस्य भूताकाशमपेक्षा अतिसौक्ष्म्यपरत्वव्यपेक्षया एवं मुक्तं न तु व्यापकत्वविपेक्षया एवं मुक्तम्। तो अयमित्यस्य प्रकृतदहराकाशपरामर्शित्वे संभवति अप्रकृत बाह्याकाशपरामर्शित्वकल्पना अनौचित्यात्। प्रकृतदहराकाशपरामर्शित्वे सति एव प्रकृत बाह्याकाश परामर्शित्वकल्पनायाः कल्पना अनौचित्यात्। प्रकृत बाह्याकाशस्य परामर्शित्वम् अभ्यन्तरा दहराकाशस्य परामर्शित्वं
अस्य कल्पनायाः औचित्यं न भवति तेनैव उपमेय भावो नान्वेति। पूर्वपक्षेण अत्र आशंकितं यद् भवता यावान् वा इति वाक्येन तत्र भूताकाश साम्य प्रतिपादनं नास्ति, किन्तु तद्वत् तदुपमा तत्र तदुपमाः तत्र उपमान उपमेय भावः अत्र निरस्यते। पूर्वपक्षेण तेनैव तस्य उपमान उपमेय भावो नान्वेति इति चेत् सत्यम् अनन्वय्यपि तन्निबध्यते अनुपमत्व द्योतनाय। तो, यदि उपमान उपमेय भावः इति अस्मिन् भवतां कश्चित् कष्टं वर्तते तर्हि मापि स्यात्। मा भूत् उपमान उपमेय भावः तस्य च अन्वयः अनन्वय्यपि तन्निबध्यते। अनन्वितः सन्नपि तस्य अत्र अवस्थितिः वर्तते, निबध्यते अनुपमत्वद्योतनाय। अनुपमत्वाद्योतनाय अर्थात् तस्य अनुपमेयत्वात्। गगनं गगनाकारं सागरः सागरोपमा अस्य ये किं वर्तते, कश्चित् साहित्य आचार्यः वर्तते किल, उपमित उपमेयः यत्र कश्चित् उपमा एव न स्यात्। अनन्वय अलङ्कारः अनन्वयालङ्कारः। गगनं गगनाकारं सागरः सागरोपमः राम रावणयोर्युद्धं राम रावणयोरिव एवं वर्तते। एवम् आचार्य एवमेव अस्ति। राम रावणयोर्युद्धं राम रावणयोरिव तत्र अन्वयः तत्र हृदयाकाशस्य कश्चित् उपमेय उपमा एव न विद्यते। तो यदि अन्वयः नास्ति भवतां मते मा भूत् अन्वयः, किन्तु स्वे महिमिनि इत्यत्र अनवय्यपि स्वस्य स्वेन आधाराधेय भावो अनाधारत्वज्ञापनाय निबध्यते। अरे अत एव राम रावणयोर्युद्धं राम रावणयोरिव इत्यादौ अनुपमत्वद्योतनाय अभेदे निबध्यमाने उपमेय भावो नान्वेति इति अनुवर्थ नाम अनन्वय अलङ्कार इत्याहुः आलङ्कारिकाः। एवं निरतिशय सूक्ष्मपरत्वेन भूताकाशे जीव्यता ये मक्षिकायाः ब्रह्माण्डकटाहस्य उपरि तने भागे मक्षिकायाः क्षुरस्य धारावत् मक्षिकायाः किं पर्णवत् मक्षिकायाः तस्य मक्षिकायाः ये कश्चित् भवति पंखा इत्यस्य संस्कृते किम् अन्वयः भवति पक्षवत् तो तत् तावानेव न भवति। तत्तु केवलं तस्य सौक्ष्म्यं ज्ञापयितुम् एवम् उपमा वर्तते, अन्यथा तु उपमा एव नास्ति। तो अत्र व्यापकोदहराकाश इत्येवं परमेश्वरपरत्वम् एव अस्य न उपपद्यते। कथं तस्मिन् पक्षे खलु आकाशशब्दस्य परमेश्वरे गौणीवृत्तिरेष्टव्या न यौगिकी वृत्तिः। तो तद् परमेश्वरपरत्वम् एव अस्य न उपपद्यते। तत् कथं नोपपद्यते कि तस्मिन् पक्षे खलु आकाशशब्दस्य परमेश्वरे गौणीवृत्ति इष्टव्या। परमेश्वर एव आकाश। तो आकाश गौणीवृत्त्या परमेश्वरस्य आकाशत्वमुक्तम्, न यौगिक्या वृत्त्या। यौगिकी वृत्तिः भवति आकाशः आकाशो वकाशः। तत्र आकाशः ये इसमें काश दीप्तौ ये आकाश शब्दस्य व्युत्पत्तिः द्वेदिमाभागः कथं भवति। कश्चित् ये अस्मित् फिट् सूत्रेभ्यस्तु न व्युत्पत्ति न भवति। कास्य दीप्तौ इति सम्पदा काशदीप्तौ यद्वा कशेर्मुट् इति मुट् प्रत्ययेषु तु तदेव काशः अच्छा काशः आपूर्वकम् हाँ आङ्कुर आसमन्तात् काशते प्रकाशते इति आकाशः। किन्तु अत्र व्यापकत्वविपेक्षया तदेव व्याप्तित्वेन काशते इति तदेव अत्र अनेन कृतं ये कथं न भवति परमेश्वरस्य उपमा कथं न व्याप्य कथं परमेश्वरपरत्वम् अस्य वाक्यस्य कथं नास्ति। तो ये कथं तस्मिन् पक्षे खलु आकाशशब्दस्य परमेश्वरे गौणीवृत्तिरिष्टव्या। जी सुन यद् एष आकाश आनन्दः न स्यात्
यो वेद निहितं गुहायां सोष्णुते हृदयं गुहायां सत्यं ज्ञानम् अनन्तं न यत्र तु आकाशः न भवति किन्तु यत्र आकाशः आकाशस्तल्लिङ्गात् इति सूत्रे अग्रेपि अस्मिन् अस्य विचारः क्रियते किन्तु आकाशः परमेश्वरे गौणीवृत्त्या आकाशः इष्टव्यः आकाशः न तु यौगिकी वृत्तिः यौगिकी वृत्तिः व्युत्पत्तिरेव यौगिकी वृत्तिः भवति आसमन्तात् साम्येन औपचारिकं परमेश्वरेषां व्याप्तत्वसाम्येन तत् क्वचित् स एव सलिलः सलिलशब्दोऽपि परमात्मना कृते परन्तु सलिलः अत्यन्तं स्वच्छत्वात् इति तद्व्याख्यात् प्रथमप्रतीत एव आसीत् इत्यादि श्रुतिषु सलिलः परमात्मा परन्तु स्वच्छत्वात् इति साम्यं तदस्तं कृते प्रथमप्रतीत रूढि अपरित्यागे प्रथमप्रतीत रूढिः भवति प्रथमप्रतीत यद् यद् केवलं प्रथमश्रुत्या यस्य यो अर्थः यो रूढि अर्थः स्फुरति रूढि अपरित्यागेन तत्पूर्वकं गौणिवृत्त्युपपत्तौ प्रथमश्रुत्याः यत् योऽर्थः प्रतीयते तस्य तम् अपरित्यज्य तत्पूर्वकं गौणीवृत्ति उपपत्तौ तत्र सिंहौ माणवकः इत्यादि प्रथम रूढि परित्य सिंहः इति पदस्य अर्थः माणवक इति पदस्य अर्थः तदनन्तरं गौणवृत्तिः भवति गौणीवृत्त्युपपत्तौ तत्परित्यागापेक्षस्य योगस्य अनुनिमेषात् यदि गौणीवृत्त्याः तत्र प्रथमप्रतीति रूढ्याः परित्यागः क्रियेते चेत् तत्र योगस्य एव उन्मेषः न भविष्यति अतएव यौगिकी वृत्तिः आकाशस्य परमेश्वर एव आकाशः इत्यत्र यौगिकी वृत्तिः न स्येत् तस्याः च आकाशवत् सर्वगत इति श्रुत्यन्तर प्रसिद्धं तत्र वत् इति प्रत्ययेन तु केवलम् आकाशोपमा इति लिखितम् व्योमवत् व्याप्तदेहाय तत्र व्योमवत् व्योमोपमा इत्यस्मिन् अर्थे लिखितम् इहापि ब्रह्मपुर इति ब्रह्मशब्देन परमेश्वरस्य उपासनात् बुद्धिस्थिरं च व्यापकत्वमेव सादृश्यनिमित्ततया अवतिष्ठते तथा च निर्देशकेन आकाशशब्देनैव उताकाशसादृश्ये प्रतिपादिते वाक्येन प्रतिपाद्यमानं सत्सादृश्यं कथमन्वेतु न कथमपि न हि यो भूताकाश वद्व्यापकः स भूताकाशे तद्व्यापक इति वाक्यं समञ्जसं भवति ये भूताकाशं यः न व्याप्नोति स भूताकाशे तद्व्यापकः इति वाक्यं समञ्जसं न भवति न च वाच्यं यथाग्नेयादीनां षण्णां यागादीनाम् अमावास्या पौर्णमास्या कालयोः तदुपत्तिवाक्यविहितयोरपि अमावास्यायाम् अमावास्यया यजेत पौर्णमास्यायां पौर्णमास्यया यजेत पौर्णमास्या यजेत इति वाक्ययोः कवनाभ्यां तृतीयान्ताभ्याम् अमावास्या पौर्णमासी पदाभ्याम् अनुद्यमानयोः अपि सप्तम्यन्तौ पौर्णमासी पद उपात्तयोः पुनर्विधानं तद्वद् इहापि स्यात् तत्र पुनर्विधानं भवति यदि षण्णाम् आदौ वाक्ये अमावास्यायाम् अमावास्यया यजेत अस्य कश्चित् किं भवति अनुष्ठायं कश्चित् उदीच्याङ्गसमापनार्थम् अस्य त्रिकम् अनुष्ठाय उदीच्याङ्गसमापनार्थप्रसङ्गः किन्तु अत्र पौर्णमासी त्रिकम् अनुष्ठाय अमावास्यां प्राप्तायाम् अमावास्या त्रिकम् अनुष्ठाय उदीच्याङ्गसमापनम् अत्र प्रासङ्गिकम् यदि यावान् वा इत्यादिकं दहराकाशस्य स्वरूपतो व्यापकपरत्वं न भवेत् किन्तु अतिसूक्ष्मपरमेव भवेत् तदा अग्रे वर्ण्यमानं द्यावा पृथिव्यादि समाधानाधारत्वं कथमुपपद्यत इति चेत् वचनबलात् ये अस्माभिः अस्य पूर्वमेव पठितं प्रमादवशात् इतः किञ्चित् संक्षेपेण अस्य पुनरावलोकनं क्रियते धरविद्योपासकस्य ब्रह्मलोकप्राप्त्यनन्तरम् उपयोगी भोगस्थानभोगोपकरण भोग्यजातम् उच्यते तत्र द्यावा पृथिवीग्रहणं सकलभोगस्थानोपलक्षणम् धरविद्योपासकः स्वाभ्यन्तरे
यावान् वा इति पदेन यत्किमपि बाह्याकाशे वर्तते तत्सर्वं हृदयाकाशेऽपि न स्यात् तु तस्य ब्रह्मलोकप्राप्तेरनन्तरं तद्भोगादीनां तत् केवलम् अर्थवादमात्रम् एव तावत् स्यात्। तो अग्निवायुचन्द्रसूर्यग्रहणं सकलभोगोपकरणोपलक्षणं यच्च इहास्ति यच्च नास्ति सर्वं तदस्मिन् समाहितम् इति भोग्यजातम् उच्यते। यदस्योपासकस्य हि लोके विद्यते यच्च इह लोके इदानीं न विद्यते नष्टं भविष्यद्वा चेतनात्मकं भोगं तत्सर्वम् अस्मिन् दहराकाशे समाहितम् इति हि तस्य अर्थः। अग्रे यो हि यस्येतः प्रेति यो हि यस्य इतः प्रेति न तं यः दर्शनाय लभते अथ ये चास्य जीवा ये च प्रीताः यच्चान्यतिच्छन् लभते सर्वं तदत्र गत्वा विन्दता। तो अत्र दहरविद्यायाः उपासकस्य अनुपासकस्य च प्रयाणे अनुपासकस्य किं अनुपासकस्य गतिः प्रैतिः इतः प्रैति न तमिह दर्शनाय लभते। यः अस्य इतः प्रैति यो हि अस्य इतः प्रैति न तम इह दर्शनाय लभते ये इतः अविदित्वाय ये तत्र ये वाक्यम् अस्य पूर्वार्धम् अत्र न दत्तं तो मन्ये ये गार्गी यः य इदम् अक्षरम् अविदित्वा अस्मात् लोकात् प्रैति स कृपणः इत्यादिवत् वाक्यवत् यः दहराकाश परमेश्वर एव दहराकाश इति अविज्ञाय प्रैति न कमिह दर्शनाय लभते। अथ ये चास्य जीवा ये च प्रेताः यच्चान्यत् इच्छन् लभते सर्वं तदत्र गत्वा विन्दते इति श्रुत्या एव अग्रे च विवृतत्वात् तच्च ब्राह्मलौकिकं भोगस्थान भोगोपकरणजातं द्विविधम्। मुक्तस्य शरीर विरहावस्थायाम् ईश्वरेणैव सृष्टम् ईश्वरेणैव सृष्टं स्वापनपदार्थजाततुल्यम् एकं तस्य शरीरवत्व दशायां तेनैव सृष्टं जागतपदार्थजाततुल्यम् अपरम्। यग्रे तन्वभावे सन्ध्यवदुपपत्ति सन्धे सृष्टिराह हि इति अस्मिन् अधिकरणे अस्य मीमांसा वर्तते। तत्र उभयं सूत्रकार चतुर्थाध्याये तन्वभावे सन्ध्यवद् उपपत्तेः इति भावे जागृतवत् इति सूत्राभ्यां विवेचयिष्यति। तत्र आद्यं जातवत् एव सूक्ष्मेपि मातुमर्हम्। स्वप्ने हि उपवर्गे अनुभूयमाने तदन्तर्गिरिनदी समुद्रादिकम् अपि अनुभूयते। उपवर्गः स्वप्ने हि उपवर्गे उपवर्गम् इति अस्य को अर्थः? शर्मा महाभाग उपवर्गे इति स्पष्टं नास्ति। उपवर्गम् आवरणं वा? तत्र आचार्यैः एव तत्र अधिगन्तुं शक्यते। तत्र प्रतीयमानानाम् अर्थानाम् एव तत्र प्रसक्तिरस्ति कीदृशाः सन्ति ऊहनीयम् आचार्यैः। स्वप्ने अच्छा स्वप्ने ही वर्तते क्यों नहीं स्वप्ने ही अपवरके अनुभूयम अपवरकः मने अपवरणम् अपावरणं तत्र आच्छादके वा तस्य संकोचहेतूना स्वप्ने ही अपवरके अनुभूयमाने तदन्तर्गिरिनदी समुद्रादिकम् अपि अनुभूयेत् अतएव स्वाप्नपदार्थजातम् आश्चर्यरूपम् इति वक्ष्यति सूत्रकारः। मायामात्रं तु कार्त्स्येन अनभिव्यक्तस्वरूपत्वात् ये अस्य तदभिप्रायम् उभे अस्मिन् इत्यादिकं भविष्यतीति किम् असम्भावितं जागरानुभूयमानस्य स्थूलस्य यावा पृथिव्यादेः दहराकाशे समाधानं तु यावान् वा इत्यादिर्भूताकाशव्यापकत्वपरतया परमेश्वरविषयत्वाङ्गीकारेऽपि संभावयितुं न शक्यते। अन्तरेव समाहिते इति देहस्य अन्तर्हृदयावच्छिन्न एव दहराकाशे द्यावा पृथिव्यादि वर्णनात् तदुं श्रुत्यान्ततो देहमेव द्यावा पृथिव्याधारं मुक्तं मत्वा अन्ते वासिभिः आक्षिप्तम् इति तं चेत् ब्रूयुः। द्यावा पृथिव्याम् आधारत्वं देहमेवापाततः उक्तम् इति दहराकाशः एव परमेश्वरः दहराकाशः इति अधिगन्तुं
ये अधिगन्तुं न शक्नुवन्ति तेषां परितोषाय यदि कश्चित् एवं देहशरीरम् एव द्यावा पृथिवी आधार इति येन यदि कश्चित् अन्तेवासी आक्षिपेति चेत् तं चेत् ब्रूयुः इत्यादि उत्तरसन्दर्भेण प्रदर्शनात् च ननु ननु एवं दहराकाशस्य अब्रह्मत्वसमर्थन उपक्रमगत ब्रह्मसङ्कीर्तनस्य को निर्वाहः कश्च एष आत्मा अपहतपाप्मे इत्यादि वाक्यशेषसङ्कीर्तितेनां ब्रह्मलिङ्गानां निर्वाहः। यदि देहमेव देहमेव द्यावा पृथिव्याधारं तर्हि एतेषाम् उपक्रमगत ब्रह्मसङ्कीर्तनस्य कः निर्वाहः येषां का गतिर्भ्या स्यात् एतेषां वाक्यानां कस्य एष आत्मा अपहतपाप्मा इत्यादि वाक्यशेषसङ्कीर्तितानां ब्रह्मलिङ्गानां कः निर्वाहः उच्यते दहराकाशसङ्कीर्तनानन्तरं तस्मिन् यद अन्तः तदन्वेष्टव्यम् इति अधिकं लिखितम्। नो चेत् शरीरस्यैव आधारत्वं परिकल्प्य धराकाशस्य उपासना भवति इति मात्रे सम्पूर्णम् उपनिषदर्थः पर्यवसिष्यत। तदन्तर्गतस्य उपासना विधीयते तद्ब्रह्म इति तद्विषयत्वेन शेषयोः सङ्गतिर्भविष्यति इति न तु तदस्मिन् यदन्तः इति तदहराकाशान्तस्य उपासना विधानानन्तरं किं तत्र विद्यत इति प्रश्नपूर्वकं यावान् वै अयमाकाशाः तावानेष अन्तर्हृदय आकाश इति उक्त्वा उभे अस्मिन् द्यावा पृथिवी इत्यादिना द्यावा पृथिव्यादिकं तदन्तर्गतम् इति निरूपितं। ततश्च तदेव उपास्यम् इति समीहितं पर्यवस्यति तत्र न उपक्रम वाक्यशेषयो संगतिः इति चेत् उच्यते द्यावा पृथिव्यादि समाधानोपन्यासानन्तरम् एतत् सत्यं ब्रह्मपुरम् इति। सत्यं ब्रह्मपुरम् इत्यनेन द्यावा पृथिव्यादि अवच्छिन्नं ब्रह्म निर्दिश्यते। तो ये तावता विरमिष्यामः। श्वः अस्य पुनः विचारः भविष्यति। Bobby, what is he Sunday? जी प्रणम्यन्ते। देखो विज्ञान भैरवी मार्तंड इति सूर्यः पर्यायः मार्तंड भैरवः सूर्यमण्डलावच्छिन्नः भगवान् भैरवः तस्यापि पर्यायः। तो अस्य व्युत्पत्तिः अस्मिन् विरूपाक्षपञ्चाशिकायां यस्मिन् असति यः मृतम् अण्डवत् मृतम् अण्डवत् प्रतिभाति तस्य नाम मृताण्डम्। तो यः तस्य यः तस्मिन् प्रविश्यतं धारयति तेन स एव मार्तण्डः। सो यो अमृताण्डनिभमरतपञ्चकं प्राणिनः स्फुरति भामयो रविः संघृतार्धमनु अन्तराहितं तद्बहिः सृजति चार्थपञ्चकम्। भामयः रविः प्रकाशात्मा परमात्मा अर्घरूपः भामयः भा प्रकाशः प्रकाशवान् चित् सूर्यः अमृताण्डनिभम् अर्थपञ्चकं प्राणिनः स्फुरति। अर्थात् शब्दस्पर्शरूपरस पृथिव्यप्तेजवायुवाकाशात्मकम् अर्थपञ्चकं यः स्फुरति रवेः सकाशात् संघृतार्धमनुअन्तराहतम्। संहारकाले संघृते संहारे सति अर्धम अनुवाहितम्। अर्धम संहारकाले संहारकाले अर्थम अर्धमनु अन्तराहितम्। अर्धम अनु अन्तराहितम् अस्य विच्छेदः एवमेव स्यात्। आन्तरस्य अर्धम अन्तराहितम्। अर्धशब्दो अर्थवाचक इति लिखितं। संघृतार्थमनुअन्तराहृतम्। संहारकाले सर्वं यत्किमपि तत्र अर्थपञ्चकं सृज्यते तत्सर्वम् अन्तः स्वाभ्यन्तरे आहितं स्वाभ्यन्तरे स्थाप्यते। किं वर्तते रक्ति अवभासन
बीजावस्थापन प्रविलापनतस्थानि विलापनतस्थानि रक्त्यवस्थापन विलापनतस्थानि अवस्थापनं भवति अन्तराहितम् अन्ते स्वाभ्यन्तरे कारणात्मना सूक्ष्म तत्र बीजरूपेण अवस्थानं तद्भवति अन्तराहित तद्बहिस्सृजति च अर्थपञ्चकं तस्मात् अर्थपञ्चकं आत्मनः आकाशः आकाशात् वायुः वायोः अग्निः इत्यादि क्रमेण सृजति अत्र प्रकाशात्मनः सूर्यः अत्र ये अत्र किञ्चित् येन अपलोड् कृतं तेन परमार्गकाली इति अस्य पदार्थ अस्य लिखितं क्रमस्तोत्रे तत्र परमार्गकाली भवति सूर्यमण्डलावच्छिन्ना भगवती कालकर्षिणी तो तस्याः एव प्रशस्तिः अस्मिन् श्लोके वर्तते यः प्रकाशात्मा सूर्यः वस्तुपिण्डोऽण्डमुच्यते तत्र तन्त्रवाङ्मयी अंडानि पृथिवी पार्थिव प्राकृतिक मायीय शाक्तभेदेन चत्वारि अंडानि तो अमृतस्येव अंडम इति अमृतांडम निभं समर्दमण्डानां भूतानां पंचसमूहो भूतपञ्चकम् एवं भूतपञ्चकं प्राणिनो हृदि संहारकाले अन्तराहृतं सत्स्फुरति रविना स्वात्मभेदेन हृदये स्थाप्यते स्वार्यते इति भावः अर्धशब्दो अर्थवाचकः तु कचित् अर्थः इति तत्र लिप्यक्षर लिपिविक्रमेण अर्थः अपि भवति अर्धशब्दो अर्थवाचकः इति समीचीनं वा अर्थः अतु शब्दार्थयोः इति शब्द अर्थः इति उभयोः अर्धं भवति शब्दः अर्धं भवति अर्थः इति कश्चित् संग्रहश्लोकः वर्तते उभयोः शब्दार्थात्मकत्वात् उभयोः अर्थवाचकत्वम् अर्धस्य अर्धवाचक अनया युक्त्या तु अर्धवाचकत्वं नूनं स्यात् यल्लघु प्रसृतम् अर्धमण्डपे इत्यादिषु अस्मिन्नेव अर्थे ग्रन्थकृता अर्धं यल्लघु प्रसृतम् अर्थमण्डले तत्रापि अर्धमण्डले इति पाठान्तरः वर्तते संहारानन्तरं पुनस्तदेव अन्तराहितम् अर्थपञ्चकं रविर्बहिःसृजति सृष्टिसंहारो बाह्यान्तरभेदेन विरसतः न तत्र पुनः सृष्टि प्रक्रियायाः पौराणिकपरम्परा अनुष्ठीयते नो चेत् सृष्टेरनन्तरं स्थितिः नूनं स्यात् वसुदेरनन्तरम् एव भवति संहारः तु क्वचित् अनेनापि लिखितं स्पन्दकारिकायाः व्याख्यायां काश्मीर तत्र स्थिरीकृत्यं न भवति यथा वैदिकेषु अकारोत्तरवर्ती अकारः सृष्टिः उकारः स्थितिः मकारः प्रलयः इति भवति प्रणवार्थानुरूप ऊहि किन्तु यत्र उकार इति स्थाने हकारः भवति शून्यं भवति तत्र अकार मकार अकार हकार मकार इति अनेन उकारः अर्थात् स्थितिकृत्यं एव न भवति आन्तरस्य लोलीभावस्य बाह्यात्मना संस्फुरणम् एव सृष्टिः तस्याशन्तप्रवेशः संहारः और अत्र स्थितिकृत्यस्य अत्र प्रसङ्ग एव न उत्थापितम् अथ इदानीं कालीशक्तेरधिकाधिकदीप्तिलाभाय विश्वसंहार इति रहस्योद्घाटनाय शक्तिस्तुतिं वर्णयन् शक्तौ भक्त्यातिशयम् अभिप्यनत् तत्र स्तुत्यस्य बहुकारं तस्य गुणानुवर्णनं तस्य स्वभावं परिकीर्त्य यदानीं नमस्क्रिया इत्यादीनां तत्र भावः क्रियते तर्हि तत्र भवति स्तुतेः तत्र किं भवति उत्कर्षः जायते यदि केवलं तत्र भगवत्याः स्वरूपमात्रं निरूप्य तस्य अभ्यन्तरे नमस्क्रिया क्रियते तो तत्र केवलं मूर्तम् अमूर्तं वा स्वरूपं दृष्ट्वा एव नमस्कारः भवति तत्र तस्य बहु उच्छ्रयः आगमिकेषु विद्वत्सु तस्य बहु सत्कारः नास्ति तादृशायाः नमस्क्रियायाः बहु सत्कारः नास्ति यद्यपि अत्र मार्तण्डकाली आपीतपतङ्गचक्रम् इत्यत्र इदानीं न स्फुरति संहृतोर्ध्वनिकरस्मृतावधि व्यक्तमण्डतनुरम्बभास्वरम् काललक्षणकला प्रदीप्तये त्वं हि विश्वरसभक्षमास्थिता विश्वरसभक्षणे
भक्षणशीलं तस्मिन् कृत्ये भवति आस्थिता मतङ्गचक्रम् अस्य यद्यपि टीकाकारेण न लिखितं किन्तु अत्र यदि अस्य कृते क्रमस्तोत्रं पूर्वमेव पठितं स्यात् अष्टमे श्लोके सुकरं भविष्यति संघर्षोर्ध्व निकरस्मृतावधि व्यक्तमण्डतनुरम्ब भास्वरं कालरक्षणकलाप्रदीप्तये त्वं हि विश्वरसभक्षमा स्थिता मोक्षतया अवभासनशीले संगतात् संहारादूर्ध्वम् अनन्तरं ये वस्तुनिकराः पदार्थप्रजाः ते ये धारिता त्वयि अवधृताः त्वयि ते स्मरणं भासनं शीलं तत् अण्डतनुः जगत्शरीरं व्यक्तं प्रकटं प्रकाशमानमेव स्मृत्या अतीतसंहारविषयकोऽनुभवः साक्षात् कृतो ब्रह्माण्डस्य अविकलभावनायां परमप्रमोदाय दृम्पते ये सूर्याचन्द्रमसौ धाता यथा पूर्वम् अकल्पयत् तत्र धातुः ब्रह्मणः यथा पूर्वं प्राक्तन प्रलयावसाने यथा प्राक्तन सृष्टिकाले प्रलयावसाने यथा सृष्टं तत् इदानीं यथावत् कथं स्फुरति इत्येव भगवत्याः महाविलासः ब्रह्माण्डस्य अविकलभावनायां परमप्रमोदाय जृम्भते स्मृत्यातीतसंहारः तत्र पुरा संहारकाले स्मृति तत्र सर्वासामेव वृत्तीनां तत्र सर्वापि वृत्तयः अस्तमिताः पुनः ततः या वृत्तिः उदैति अहमाकारा सुखमम् अस्वाप्सं न किञ्चिदवेदिशम् इत्याकारा वृत्तिः भवति स्मृत्यातीत पुनः सा वृत्तिः संहारविषयो विषयको अनुभवः संहार सुखमम् अस्वाप्सं तत् अनुभवः साक्षात् कृतो एवं यथा व्यष्टिसमीरे सुषुप्त्यवसाने सुखमम् अस्वाप्सम् इति प्रत्ययः इति प्रत्यभिज्ञानं भवति एवं हिरण्यगर्भस्य समष्टि पक्षेपि एवमेव ऊहनीयं सूर्याचन्द्रमसौ धाता यथा पूर्वम् अकल्पयत् इति यथा प्राक्तनसृष्टेः तत्र भगवत्या अनुगृहीता चित्शक्तेः सप्तब्रह्मावच्छिन्न चैतन्यस्य संचारेण हिरण्यगर्भः धाता यथा पूर्वम् उपकल्पयति नो प्रतिसृष्टिः भिन्नं भिन्नं स्यात् चेत् तर्हि किम् अनवस्था एव तावत् स्यात् जगदान्त्यं स्यात् ननु किमर्थं ये अस्य कदाचित् एवंविधो अर्थः अपि केन कृतं शर्ममाभागा यथा पूर्वम् अकल्पयत् अर्थात् न कदाचित् अनीदृशं जगत् भवितुम् अर्हति आचार्य शाश्वतत्वात् यतत् वर्तते ब्रह्माण्डम् अभिव्यक्तिरूपं यथा पूर्वम् अकल्पयत् इत्येव अर्थः पूर्वतः विद्यमानस्यैव नूतनरूपेण ब्रह्माण्डान्तररूपेण परिकल्पनमेव यथा पूर्वम् न इत्यर्थः कदाचित् अनीदृशं जगत् सत्यं एवंविधोऽपि अर्थः अस्मात् ऊहितुं शक्यते सत्यं सत्यम् आचार्य कालो लक्ष्यते यया तथोक्त्या या कला संहारकाली तस्याः प्रदीप्तये भासरत्वाभिवृत्तये त्वं संहारकाली शिवस्य सुखदुःखारि आदिद्वन्द्वगर्भितस्य रस आस्वादमानो अनुभवः तं भक्षयति इति तच्छीला कर्तरि अच् प्रत्ययः तमास्थित इ कर्तरि अच् ये किं वर्तते कर्तरि अच् कृतकर्तरि न ताच्छील्ये कर्तरि अच् प्रत्ययः भवति तमास्थिता पूर्वोक्तानुभूति स्वारस्य प्राप्तये समाश्रितासि तत्र सर्वेषु क्रमेषु सृष्टिक्रम एव सर्वश्रेष्ठः परमेश्वर्याः पारमेश्वर्य प्रकाशन सौलभ्यात् महेश्वराभिनव गुप्तः अपि तत्र लिखति सृष्टिं ततः सृष्टिं यजेत् धीरः ये परात्रिशिकायां मूले वर्तते विवरणेव ततः सृष्टिं यजेत् धीरः सृष्टिक्रम एव सर्वश्रेष्ठः परमेश्वर्याः पारमैश्वर्य प्रकाशन सौलभ्यात् ततः स्थितिक्रम यत्र सविकल्पकं वेयज्ञानस्य अनुभववैविध्यं सृष्टेः पल्लवः स्थितिः बीजादङ्कुरितोऽपि वृक्षः पुष्पपल्लवफलादिरहितः कष्टायैव क्रमते स्थित्यैव सृष्टिकौशलक्रमोऽनुभूयते तज्ञैः तत् किमधिकं स्थितिमन्तरा सृष्टि चाकिचिक्य
नैरर्थक्यमेव प्रज्ञावताम्। अच्छा तर्ह्येव स्थितिमन्तरा सृष्टिः चागचित्यक नैरर्थक्यमेव प्रज्ञावताम्। तदनन्तरं संहारक्रमस्य उद्यम वैभवालोकनक्रमः। उद्यमः अन्तःपरिस्पन्द इत्यादि अवलोकनक्रमः संहारः भवति। स च सृष्टिस्थितिभ्याम् अपि गुरुतरः। संहारः सृष्टिस्थितिभ्यामपि गुरुतरः। न हि कश्चित् स्वयं सृष्टं पालयितुं विकर्तुं नाशयितुं वा चिन्तयेदपि कथं तत् कर्तुं ज्ञानक्रिययोः ज्ञानस्यैव उत्तमत्वं सर्ववादिसम्मतम्। अत्रापि दण्डमुण्डक्रमेण मुण्डनं ज्ञानरूपेण इति नीत्या तस्य समर्थनं जननी जठरगह्वरान्तरवास क्लेशमनुभवं हि जनः ये दण्डिमुण्डी न्यायेन दण्डिमुण्डिक्रमेण मुण्डनं ज्ञान दण्डमुण्डक्रमेण। ये दण्डी मुण्डी इति क्रमः क्वचित् अस्माभिरव्यधीतं तन्त्रागमेषु। मुण्डनं ज्ञानरूपेण इति नीत्या तस्य समर्थनं जननी जठरगह्वरान्तवास क्लेशमनुभवन् हि जनः सृष्ट्या उदास्ते। गर्भवासो हि उपद्रवानुभूतीनां पराभूमिः। एतत्र अधीतं भविभट्टजी स्मर्यते प्रपञ्चसारे। जी ये गर्भवास इत्यादि उपद्रवानां तत्र बहु विस्तीर्णं निरूपणं वर्तते। सा च सृष्टिः विनाशाय विनाशाघ्रात उत्पादः इति नीत्या मरणम् अनुभूत्य विना उता एव नात्यन्तं स्पृहा जननादौ स्थितिरपि लवणेन्धनतैलघृतादिचिन्तानुप्राणिता अपमानभूमिरेव। ये स्थितिः उपजीव्यानाम् अलाभे स्थितिः कुतस्मात् स्यात्। तत्र तैलघृतादिचिन्तया एव स्थितिर्भवति। न हि कश्चित् प्राज्ञश्चिन्ता पिशाच्या आक्रान्तः जीवनम् अनुक्षणं मृष्यात् सुखदुःखे लाभालाभौ जयाजयो दन्दोपपलवो भूतौ न सुखकरौ सचेतसां तज्जन्ममय्या पीडया स्थितिमय्या चिन्तया च निखिलोऽपि लोक उभयमपि दुःखानुभूतिग्रस्ततया एव किं करोति परामृशति। दुःखानुभूतिग्रस्ततया एव परामर्शति। तापत्रयाभिघातात् जिज्ञासा भवति न वा? तापत्रयाभिघातात् जिज्ञासा। अस्मद्गृहे तु पंचकृत्यानि स्वभावभूतानि इति स्वभावभूते वस्तूनि न काप्यन्। अस्मद्गृहे नाम आगमशास्त्रे। तत्र स्थितिकृत्ये बाधायाः सति कश्चिदुच्चावचत्वम् आवेक्षा गर्भजन्मादि कर्मजाततया नृणाम् इति मनु वचनम् अनुसृत्य पुराणादि श्रवणेभ्यः जातनिर्वेदस्य एव क्वचित् कदाचित् परमार्थे प्रवृत्तिर्भवति। किन्तु अत्र परमार्थे प्रवृत्तिर्भवेत् न वा भवेत् तत्र पंचकृत्यानां सातत्यं सदैव वर्तते। ये अत्र घटकुम्भवत् एकेन लिखितं तत्र अस्माकं ये किं भवति घटीयन्त्रवत् भवति और चक्रनेमिवत्। तत्र प्रपञ्च मातृकाचक्रविवेके तत्र भवति ध्रुवं भवति तुरीयातीतः तुरीयातीतस्य पुनः ततः प्रसरः न भवति। तुरीयावस्थातः जागृतस्वप्नश्रुति स्वप्ने जागृति बाह्य येष पुरुषो माया परिभ्रामितः। तो एवं ततः परिभ्रमेण अस्यां भूमौ सुखं दुःखं बन्ध मोक्षश्चितिर्जडः घटकुम्भवत् एकार्थः शब्दः। अत एव पंचकृत्यानि स्वभावभूतानीति पंचकृत्यः परमेश्वरः। तथा च संहारेऽपि स्वात्मस्वभाव एव इति विश्वरसभक्षणं सम्यगेव। विश्वरसभक्षणं ये मार्तण्डमापीत पतङ्गचक्रम् अत्र अस्य बहु रमणीयं व्याख्यानं वर्तते। किन्तु इदानीम् अस्माभिः बहुकालपूर्वं 83तमे वर्षे अहम् एनं कण्ठस्थं कृतवान् क्रमस्तोत्रम्। भूतचक्रमधुकोशसंभृतम् भूतचक्रमधुकोशसंभृतम् तत्तदर्थमधुपातुमुत्सुकः तत्तदर्थमधुपातुमुत्सुकः यन्मरीचिविषयः सभास्कर यन्मरीचिविषयः सभास्करः त्वदृचौ शलभवत् प्रतीयते। त्वदृचौ शलभवत् प्रलीयते। त्वदृचौ शक्तिरुचौ शलभवत् प्रतीयते। शलभाः यथानीं पतङ्गादयः ज्वालां वीक्ष्य तं प्रति धावमानाः तस्मिन् शलभा इव दानवेन्द्राः यदा शलभाः तत्र
दीपशिखायां निपत्य म्रियन्ते एवं एवं मरीचि विषयः स भास्करः अर्थात भास्करः और तत्मरीच भास्कर इति पदेन चित् सूर्यः अभिप्रेत चित् सूर्यः यद्वा मार्तण्डकालिकायाः स्तवनपरोऽयं श्लोकः। भूतचक्रं मधुकोशसंवृतं मधुः भवति देवमधुत्वेन इयं वाव मधु इयं वाव सरघा तत्र मधु तत्र ब्राह्मणं वर्तते तैत्तिरीयारण्यके किन्तु मम मते तु मधुकोशः भवति मधुनाडीत्वेन रूपणं कृतं लप्यते आदित्यस्य चतुरस्रं मधु इत्यते अस्मिन् सूक्ते विभ्राट् अनुवाके विभ्राट् सूक्ते अधीतं भवता विभ्राट् सूक्तं भवि विभ्राट् शिखत् पिबतु मधुवायुर्दधत्यज्ञपताव विहिरुतं विभ्राट् बृहत् पिबतु सौम्यं मधुवायुर्दधत्। तत्र मधु इत्यनेन यद्यपि कर्मफलम् इति अर्थः कृतः तत्र देवमधुः ये मधु ब्राह्मणे देव तत्र देवमधुत्वेन वर्णनं मरीचीनां मधुनाडीत्वेन रूपणं कृतम्। आदित्यस्य चतुरस्रं मधु विद्यते क्षरणं चोपवर्ण्यः सूर्यस्य रोहितं रूपम् और मधुकोशस्य सत्तामधुभाव्य तत्पातं प्रवृत्तानां सूर्यसहितमरीचीनां विवर्षशक्तौ प्रलय उपवर्णितः। तं मधुं पातुं ये तत्र गच्छन्ति अर्थात् यतन्ते ते तस्मिन्नेव निपत्य प्रविलीय। कथं विलीयन्ते यथा शलभाः ज्योतिः स्वरूपं अवलोक्य तं प्रति धावमानाः तस्मिन्नेव गत्वा दग्धाः तस्मिन्नेव प्रविलीयन्ते। इतः अग्रे श्वः विचारयिष्यामः। ॐ नमोऽहं पदार्थाय लोकानां सिद्धेदवे सच्चिदानन्दरूपाय शिवाय परमात्मने ॐ नमः शिवाय सततं पञ्चकृत्यविधायिने चिदानन्दघनस्वात्मा परमात्मा वास नारायण